Mantra Pushpanjali is a popular prayer in India. It is a unique prayer of Hindus. It means offering flowers in the form of mantra. It is the final prayer sung at the end of aartis. The word Mantra Pushpanjali is made up of three elements: mantra, pushpa, and anjali. वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव शुभकरेषु सर्वदा ओम यज्ञेन यज्ञमेजंत देवास्थानि धर्माणि प्रतमानां सन्ति नाकं महिमानं सच्यन्त्यत्र पूर्वे साध्यः सन्ति देवाः ओम राजाधिराजाय प्रसय्य साहिने नमो वयम वैष्णाय कुर्महे समे कामान काम कामाय मह कामेश्वरो वैष्णो ददादु कुबेराय वैष्णवनाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भौजं स्वराज्यं वैराज्यं पारमिष्टं राज्यं महाराजमाधिपत्यमयं समन्त पर्यायस्य सर्वभौम सर्वायुष अंतदपदर्थ त्रिवैसमुद्रपयन्तायां एकरायति तत्पीशु श्लोको भीतो मारुतः परिवेष्टारो मारुतस्य वसन गृहे अवीक्षिति स कामे प्रे विश्वे देवाः सभासतः इति एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् श्री शुभं भवतु।